श्रीदेवर्षिकृतं गजाननस्तोत्रम् श्रीगणेशाय नमः। शान्तिरूपधरं लोभं दृष्ट्वा देवर्षयो मलाः गजाननं निजं नाथं हर्षितानेमुरादरात्। गजाननं पूजयित्वा विधानेन सुरर्षयः पुनः प्रणम्य तं सर्वे तुष्टुवुः करसम्पुटे। देवर्षय ऊचुः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामः। मुनीन्द्रवन्द्यं विधिबोधहीनं सुबुद्धिदं बुद्धिधरं प्रशान्तं विकारहीनं सकलामकं वै गजाननं भक्तियुतं भजामः। अमेयरूपं हृदि संस्थितं तं ब्रह्माहमेकं भ्रमणाशकारम् अनादिमध्यान्तमपाररूपं गजाननं भक्तियुतं भजामः। जगत्प्रमाणं जगदीशमेव मगम्यमाद्यं जगदादिहीनम् अनात्मनां मोहप्रदं पुराणं गजाननं भक्तियुतं भजामः। न पृथ्वीरूपं न जलप्रकाशनं न तेजसस्थं न समीरसस्थं न खेगतं पञ्चविभूतिहीनं गजाननं भक्तियुतं भजामः। न विश्वगं तेजसगं न प्राज्ञं समष्टिव्यष्टिस्थमनन्तगं तं गुणैर्विहीनं परमार्थभूतं गजाननं भक्तियुतं भजामः। गणेशगं नैव च विन्दुसंस्थं न देहिनं बोधमयं न ढुण्डी सुयोगहीनं प्रवदन्ति तत्स्थं गजाननं भक्तियुतं भजामः। अनागतं ग्रेवगतं गणेशं कथं तदाकारमयं वदामः। तथापि सर्वं प्रतिदेहसंस्थं गजाननं भक्तियुतं भजामः। यदि त्वया नाथ घृतं न किञ्चित् तदा कथं सर्वमिदं भजामि। अतो महात्मानमचिन्त्यमेवं गजानन भक्तियुतं भजामः। सुसिद्धदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् अकामिकानां भवबन्धहारं गजाननं भक्तियुतं भजामः। सुरेन्द्रसेव्यं ह्यसुरैः सुसेव्यं समानभावेन विराजयन्तम् अनन्तबाहो मूषकध्वजं तं गजाननं भक्तियुतं भजामः। सदा सुखानन्दमयं जले च समुद्रजे इक्षुरसे निवासं द्वन्द्वस्य यानेन च नाशरूपे गजाननं भक्तियुतं भजामः। चतुः पदार्था विविध प्रकाशस्तदेव हस्तं शुचस्तुर्भुजं तं अनाथनाथं च महोदरं वै गजाननं भक्तियुतं भजामः। महाकुमारूढमकालकालं विदेहयोगेन च लभ्यमानं अमायिनं मायिकमोहदं तं गजाननं भक्तियुतं भजामः। रविस्वरूपं रविभासहीनं हरिस्वरूपं हरिबोधहीनं शिवस्वरूपं शिवभासनाशं गजाननं भक्तियुतं भजामः। महेश्वरीस्थं च सुशक्तिहीनं प्रभुं परेशं परवन्द्यमेवम्
अचालकं चालकबीजरूपं गजाननं भक्तियुतं भजामः। शिवादिदेवश्च खगैश्च वन्द्यं नरैर्लता वृक्षपशुप्रमुख्यैः चराचरैर्लोकविहीनमेव गजाननं भक्तियुतं भजामः। मनोवचो हीनतया सुसंस्थं निवृत्तिमात्रं ह्यजमव्ययं तं तथापि देवं पुरसंस्थितं तं गजाननं भक्तियुतं भजामः। वयं सुधन्या गणपस्तवेन तथैव मर्त्यार्चनतस्तथैव गणेशरूपाश्च कृतास्त्वया तं गजाननं भक्तियुतं भजामः। गजाख्यबीजं प्रवदन्ति वेदास् तदेव चिह्नेन च योगिनस्त्वां गच्छन्ति तेनैव गजाननं तं गजाननं भक्तियुतं भजामः। पुराणवेदाः शिवविष्णुकाद्या मराशुकाद्या गणपस्तवेव विकुण्ठितः किं च वयं स्तवामो गजाननं भक्तियुतं भजामः। मुदगल उवाच एवं स्तुत्वा गणेशानं नेमुः सर्वे पुनः पुनः तानुत्थाप्य वचो रम्यं गजानन उवाच। गजानन उवाच वरं ब्रूत महाभागा देवः सर्षिगणः परं स्तोत्रेण प्रीतिसंयुक्तो दास्यामि वाञ्छितं परं। गजानन वचः श्रुत्वा हर्षयुक्ता सुरर्षयः जगुस्तं भक्तिभावेन साश्रुनेत्रा प्रजापते। देवर्षय ऊचुः यदि गजानन स्वामिन् प्रसन्नो वरदोऽसि मे तदा भक्तिं दृढां देहि लोभहीनां त्वदीयकां। लोभासुरस्य देवेशां कृता शान्तिः सुखप्रदा तया गजदिदं सर्वं वरयुक्तं कृतं त्वया। अधुना देवदेवेशां कर्मयुक्ता द्विजातयः भविष्यन्ते धरायां वयं स्वस्थानगास्तथा स्वस्वधर्मरतः सर्वे कृतास्त्वया गजानन। अतः परं वरं ढुण्डे याचमानः किमप्यहो यदा ते स्मरणं नाथ करिष्यामो वयं प्रभो। तदा सङ्कटहीनान्वै कुरु त्वं नो गजानन। एवमुक्त्वा प्रणेमुस्तं गजाननमनामयं तानुवाच स प्रीत्यात्मा भक्ताधीनः स्वभावतः। गजानन उवाच यद्यच्च प्रार्थितं देवा मुनयः सर्वमञ्जसा भविष्यति न सन्देहो मत्स्यमृत्या सर्वदा हि वः। भवत्कृतमदीयं मे स्तोत्रं सर्वत्र सिद्धिदं भविष्यति विशेषेण मम भक्तिप्रदायकं। पुत्रपौत्रप्रदं पूर्णं धनधान्यप्रवर्धनं सर्वसम्पत्करं देवाः पठनाच्छ्रवणात् नृणां मारणोच्चाटनादीनि नश्यन्ति स्तोत्रपाठतः। परकृत्यं च विप्रेन्द्राम् अशुभं नैव बाधते संग्रामे जयदं चैव यात्राकाले फलप्रदं। शत्रुच्चाटनादिषु च प्रशस्तं तद्भविष्यति कारागृहतस्यैव बन्धनाशकरं भवेत्। असाध्यं साधयेत् सर्वं मनेनैव सुरर्षय। 21 वारं तत्
चैकविंशद्दिनावधिं प्रयोगं यः करोत्येव सर्वसिद्धियुतो भवेत्। धर्मार्थकाममोक्षाणां ब्रह्मभूतस्य दायकं भविष्यति न संदेहः स्तोत्रं मद्भक्तिवर्धनम्। एवमुक्त्वा गणाधीशस्तत्रैवान्तरधीयताम्। मुद्गलपुराणान्तर्गतं गजाननस्तोत्रं श्रीगजाननार्पणमस्तु। ॐ गं गणपतये नमः। शान्तिरूपधरं लोभं दृष्ट्वा देवर्षयो मलाः गजाननं निजं नाथं हर्षिता नेमुरादरात्। गजाननं पूजयित्वा विधानेन सुरर्षयः पुनः प्रणम्य तं सर्वे तुष्टुवुः करसम्पुटे। देवर्षय ऊचुः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामः। मुनीन्द्रवन्द्यं विधिबोधहीनं सुबुद्धिदं बुद्धिधरं प्रशान्तं विकारहीनं सकलामकं वै गजाननं भक्तियुतं भजामः। अमेयरूपं हृदि संस्थितं तं ब्रह्माहमेकं भ्रमणाशकारम् अनादिमध्यान्तमपाररूपं गजाननं भक्तियुतं भजामः। जगत्प्रमाणं जगदीशमेव मगम्यमाद्यं जगदादिहीनम् अनात्मनां मोहप्रदं पुराणं गजाननं भक्तियुतं भजामः। न पृथ्वीरूपं न जलप्रकाशनं न तेजसस्थं न समीरसस्थं न खेगतं पञ्चविभूतिहीनं गजाननं भक्तियुतं भजामः। न विश्वगं तेजसगं न प्राज्ञं समष्टिव्यष्टिस्थमनन्तगं तं गुणैर्विहीनं परमार्थभूतं गजाननं भक्तियुतं भजामः। गणेशगं नैव च विन्दुसंस्थं न देहिनं बोधमयं न ढुण्ढी सुयोगहीनं प्रवदन्ति तत्स्थं गजाननं भक्तियुतं भजामः। अनागतं ग्रेवगतं गणेशं कथं तदाकारमयं वदामः। तथापि सर्वं प्रतिदेहसंस्थं गजाननं भक्तियुतं भजामः। यदि त्वया नाथ घृतं न किञ्चित् तदा कथं सर्वमिदं भजामि। अतो महात्मानमचिन्त्यमेवं गजानन भक्तियुतं भजामः। सुसिद्धदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् अकामिकानां भवबन्धहारं गजाननं भक्तियुतं भजामः। सुरेन्द्रसेव्यं यसुरैः सुसेव्यं समानभावेन विराजयन्तं अनन्तबाहो मूषकध्वजं तं गजाननं भक्तियुतं भजामः। सदा सुखानन्दमयं जले च समुद्रजे इक्षुरसे निवासं द्वन्द्वस्य यानेन च नाशरूपे गजाननं भक्तियुतं भजामः। चतुः पदार्था विविध प्रकाशस्तदेव हस्तं शुचस्तुर्भुजं तम् अनाथनाथं च महोदरं वै गजाननं भक्तियुतं भजामः। महाकुमारूढमकालकालं विदेहयोगेन च लभ्यमानं
अमायिनं मायिकमोहदं तं गजाननं भक्तियुतं भजामः। रविस्वरूपं रविभासहीनं हरिस्वरूपं हरिबोधहीनं शिवस्वरूपं शिवभासनाशं गजाननं भक्तियुतं भजामः। महेश्वरीस्थं च सुशक्तिहीनं प्रभुं परेशं परवन्द्यमेव अचालकं चालकबीजरूपं गजाननं भक्तियुतं भजामः। शिवादिदेवश्च खगैश्च वन्द्यं नरैर्लता वृक्षपशुप्रमुखे चराचरैर्लोकविहीनमेव गजाननं भक्तियुतं भजामः। मनोवचोहीनतया सुसंस्थं निवृत्तिमात्रं यजमव्ययं तं तथापि देवं पुरसंस्थितं तं गजाननं भक्तियुतं भजामः। वयं सुधन्या गणपस्तवेन तथैव मर्त्यार्चनतस्तथैव गणेशरूपाश्च कृतास्त्वया तं गजाननं भक्तियुतं भजामः। गजाख्यबीजं प्रवदन्ति वेदास् तदेव चिह्नेन च योगिनस्त्वां गच्छन्ति तेनैव गजाननं तं गजाननं भक्तियुतं भजामः। पुराणवेदाः शिवविष्णुकाद्या मराशुकाद्या गणपस्तवेवै विकुण्ठितः किं च वयं स्तवामो गजाननं भक्तियुतं भजामः। मुदगल उवाच एवं स्तुत्वा गणेशानं नेमुः सर्वे पुनः पुनः तानुत्थाप्य वचो रम्यं गजानन उवाच। गजानन उवाच वरं ब्रूत महाभागा देवः सर्षिगणः परं स्तोत्रेण प्रीतिसंयुक्तो दास्यामि वाञ्छितं परं। गजानन वचः श्रुत्वा हर्षयुक्ता सुरर्षयः जगुस्तं भक्तिभावेन साश्रुनेत्रा प्रजापते। देवर्षय ऊचुः यदि गजानन स्वामिन् प्रसन्नो वरदोऽसि मे तदा भक्तिं दृढां देहि लोभहीनां त्वदीयकां। लोभासुरस्य देवेशं कृता शान्तिः सुखप्रदा तया गजदिदं सर्वं वरयुक्तं कृतं त्वया। अधुना देवदेवेश कर्मयुक्ता द्विजातयः भविष्यन्ते धरायां वयं स्वस्थानगास्तथा स्वस्वधर्मरतः सर्वे कृतास्त्वया गजानन। अतः परं वरं ढुण्डे याचमानः किमप्यहो यदा ते स्मरणं नाथ करिष्यामो वयं प्रभो तदा संकटहीनान् कुरु त्वं नो गजानन। एवमुक्त्वा प्रणेमुस्तं गजाननमनामयं तानुवाच स प्रीत्यात्मा भक्ताधीनः स्वभावतः। गजानन उवाच यद्यच्च प्रार्थितं देवा मुनयः सर्वमञ्जसा भविष्यति न सन्देहो मत्स्यमृत्या सर्वदा हि वः। भवत्कृतमदीयं मे स्तोत्रं सर्वत्र सिद्धिदं भविष्यति विशेषेण मम भक्तिप्रदायकं। पुत्रपौत्रप्रदं पूर्णं धनधान्यप्रवर्धनं सर्वसम्पत्करं देवाः पठनात् श्रवणात् नृणां मारणोच्चाटनादीनि नश्यन्ति स्तोत्रपाठतः। परकृत्यं च विप्र
विप्रेन्द्राम् अशुभं नैव बाधते संग्रामे जयदं चैव यात्राकाले फलप्रदम् शत्रुच्चाटनादिषु च प्रशस्तं तद्भविष्यति कारागृहतस्यैव बन्धनाशकरं भवेत् असाध्यं साधयेत् सर्वं मनेनैव सुरर्षयम् 21 वारं तत् चैकविंशद्दिनावधिं प्रयोगं यः करोत्येवं सर्वसिद्धियुतो भवेत् धर्मार्थकाममोक्षाणां ब्रह्मभूतस्य दायकं भविष्यति न संदेहः स्तोत्रं मद्भक्तिवर्धनम् एवमुक्त्वा गणाधीशस्तत्रैवान्तरधीयताम् मुद्गलपुराणान्तर्गतं गजाननस्तोत्रं श्रीगजाननार्पणमस्तु। ॐ गङ्गणपतये नमः। शान्तिरूपधरं लोभं दृष्ट्वा देवर्षयो मलाः गजाननं निजं नाथं हर्षिता नेमुरादरात् गजाननं पूजयित्वा विधानेन सुरर्षयः पुनः प्रणम्य तं सर्वे तुष्टुवुः करसम्पुटैः देवर्षय ऊचुः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामः मुनीन्द्रवन्द्यं विधिबोधहीनं सुबुद्धिदं बुद्धिधरं प्रशान्तं विकारहीनं सकलामकं वै गजाननं भक्तियुतं भजामः अमेयरूपं हृदि संस्थितं तं ब्रह्माहमेकं भ्रमणाशकारम् अनादिमध्यान्तमपाररूपं गजाननं भक्तियुतं भजामः जगत्प्रमाणं जगदीशमेव मगम्यमाद्यं जगदादिहीनम् अनात्मनां मोहप्रदं पुराणं गजाननं भक्तियुतं भजामः न पृथ्वीरूपं न जलप्रकाशनं न तेजसस्थं न समीरसस्थं न खेगतं पञ्चविभूतिहीनं गजाननं भक्तियुतं भजामः न विश्वगं तेजसगं न प्राज्ञं समष्टिव्यष्टिस्थमनन्तगं तं गुणैर्विहीनं परमार्थभूतं गजाननं भक्तियुतं भजामः गणेशगं नैव च विन्दुसंस्थं न देहिनं बोधमयं न ढुण्ढी सुयोगहीनं प्रवदन्ति तत्स्थं गजाननं भक्तियुतं भजामः अनागतं ग्रैवगतं गणेशं कथं तदाकारमयं वदामः तथापि सर्वं प्रतिदेहसंस्थं गजाननं भक्तियुतं भजामः यदि त्वया नाथ घृतं न किञ्चित् तदा कथं सर्वमिदं भजामि अतो महात्मानमचिन्त्यमेवं गजानन भक्तियुतं भजामः सुसिद्धदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् अकामिकानां भवबन्धहारं गजाननं भक्तियुतं भजामः सुरेन्द्रसेव्यं यसुरैः सुसेव्यं समानभावेन विराजयन्तम् अनन्तबाहो मूषकध्वजं तं गजाननं भक्तियुतं भजामः सदा सुखानन्दमयं जले च समुद्रजे इक्षुरसे निवासं द्वन्द्वस्य यानेन च नाशरूपे
गजाननं भक्तियुतं भजामः चतुः पदार्था विविध प्रकाशस्तदेव हस्तं शुचस्तुर्भुजं तं अनाथनाथं च महोदरं वे गजाननं भक्तियुतं भजामः महाकुमारूढमकालकालं विदेहयोगेन च लभ्यमानम् अमायिनं मायिकमोहदं तं गजाननं भक्तियुतं भजामः रविस्वरूपं रविभासहीनं हरिस्वरूपं हरिबोधहीनं शिवस्वरूपं शिवभासनाशं गजाननं भक्तियुतं भजामः महेश्वरीस्थं च सुशक्तिहीनं प्रभुं परेशं परवन्द्यमेव अचालकं चालकबीजरूपं गजाननं भक्तियुतं भजामः शिवादिदेवैश्च खगैश्च वन्द्यं नरैर्लता वृक्षपशुप्रमुखे चराचरैर्लोकविहीनमेव गजाननं भक्तियुतं भजामः मनोवचो हीनतया सुसंस्थं निवृत्तिमात्रं यजमव्ययं तं तथापि देवं पुरसंस्थितं तं गजाननं भक्तियुतं भजामः वयं सुधन्या गणपस्तवेन तथैव मर्त्यार्चनतस्तथैव गणेशरूपाश्च कृतास्त्वया तं गजाननं भक्तियुतं भजामः गजाख्यबीजं प्रवदन्ति वेदास्तदेव चिह्नेन च योगिनस्त्वां गच्छन्ति तेनैव गजाननं तं गजाननं भक्तियुतं भजामः पुराणवेदाः शिवविष्णुकाद्या मराशुकाद्या गणपस्तवे वै विकुण्ठितः किं च वयं स्तवामो गजाननं भक्तियुतं भजामः मुदगल उवाच एवं स्तुत्वा गणेशानं नेमुः सर्वे पुनः पुनः तानुत्थाप्य वचो रम्यं गजानन उवाच गजानन उवाच वरं ब्रूत महाभागा देवः सर्षिगणः परं स्तोत्रेण प्रीतिसंयुक्तो दास्यामि वाञ्छितं परं गजानन वचः श्रुत्वा हर्षयुक्तासुरर्षयः जगुस्तं भक्तिभावेन साश्रुनेत्रा प्रजापते देवर्षय ऊचुः यदि गजानन स्वामिन् प्रसन्नो वरदोऽसि मे तदा भक्तिं दृढां देहि लोभहीनां त्वदीयकां लोभासुरस्य देवेशां कृता शान्तिः सुखप्रदा तया गजदिदं सर्वं वरयुक्तं कृतं त्वया अधुना देवदेवेशां कर्मयुक्ता द्विजातयः भविष्यन्ति धरायां वयं स्वस्थानगास्तथा स्वस्वधर्मरतः सर्वे कृतास्त्वया गजानन अतः परं वरं ढुण्डे याचमानः किमप्यहो यदा ते स्मरणं नाथ करिष्यामो वयं प्रभो तदा संकटहीनान्वै कुरु त्वं नो गजानन एवमुक्त्वा प्रणेमुस्तं गजाननमनामयं तानुवाच सप्रीत्यात्मा भक्ताधीनः स्वभावतः गजानन उवाच यद्यच्च प्रार्थितं देवा मुनयः सर्वमञ्जसा भविष्यति न सन्देहो मत्स्यमृत्या सर्वदा हि वः भवत्कृतमदीयं मे
स्तोत्रं सर्वत्र सिद्धिदं भविष्यति विशेषेण मम भक्ति प्रदायकं पुत्र पौत्र प्रदं पूर्णं धन धान्य प्रवर्धनं सर्वसंपत्करं देवाः पठनात् श्रवणात् नृणां मारणोच्चाटनादीनि नश्यन्ति स्तोत्रपाठतः परकृत्यं च विप्रेन्द्राम् अशुभं नैव बाधते संग्रामे जयदं चैव यात्राकाले फलप्रदं शत्रुच्चाटनादिषु च प्रशस्तं तद्भविष्यति कारागृहतस्यैव बन्धनाशकरं भवेत् असाध्यं साधयेत् सर्वं मनेनैव सुरर्षयम् 21 तत् चैकविंशद्दिनावधिं प्रयोगं यः करोत्येवं सर्वसिद्धियुतो भवेत् धर्मार्थकाममोक्षाणां ब्रह्मभूतस्य दायकं भविष्यति न संदेहः स्तोत्रं मद्भक्तिवर्धनम् एवमुक्त्वा गणाधीशस्तत्रैवान्तरधीयताम् मुद्गलपुराणान्तर्गतं गजाननस्तोत्रं श्रीगजाननार्पणमस्तु। ॐ गङ्गणपतये नमः। शान्तिरूपधरं लोभं दृष्ट्वा देवर्षयो मलाः गजाननं निजं नाथं हर्षिता नेमुरादरात् गजाननं पूजयित्वा विधानेन सुरर्षयः पुनः प्रणम्य तं सर्वे तुष्टुवुः करसम्पुटैः देवर्षय ऊचुः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामः मुनीन्द्रवन्द्यं विधिबोधहीनं सुबुद्धिदं बुद्धिधरं प्रशान्तं विकारहीनं सकलामकं वै गजाननं भक्तियुतं भजामः अमेयरूपं हृदि संस्थितं तं ब्रह्माहमेकं भ्रमणाशकारम् अनादिमध्यान्तमपाररूपं गजाननं भक्तियुतं भजामः जगत्प्रमाणं जगदीशमेव मगम्यमाद्यं जगदादिहीनम् अनात्मनां मोहप्रदं पुराणं गजाननं भक्तियुतं भजामः न पृथ्वीरूपं न जलप्रकाशनं न तेजसंस्थं न समीरसंस्थं न खेगतं पञ्चविभूतिहीनं गजाननं भक्तियुतं भजामः न विश्वगं तेजसगं न प्राज्ञं समष्टिव्यष्टिस्थमनन्तगं तं गुणैर्विहीनं परमार्थभूतं गजाननं भक्तियुतं भजामः गणेशगं नैव च विन्दुसंस्थं न देहिनं बोधमयं न ढुण्डी सुयोगहीनं प्रवदन्ति तत्स्थं गजाननं भक्तियुतं भजामः अनागतं ग्रैवगतं गणेशं कथं तदाकारमयं वदामः तथापि सर्वं प्रतिदेहसंस्थं गजाननं भक्तियुतं भजामः यदि त्वया नाथ घृतं न किञ्चित् तदा कथं सर्वमिदं भजामि अतो महात्मानमचिन्त्यमेवं गजानन भक्तियुतं भजामः सुसिद्धदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् अकामिकानां भवबन्धहारं गजाननं भक्तियुतं भजामः
सुरेन्द्र सेव्यं ह्यसुरैः सुसेव्यं समान भावेन विराजयन्तम् अनंत बाहो मूषकध्वजं तं गजाननं भक्तियुतं भजामः सदा सुखानन्दमयं जले च समुद्रजे इक्षुरसे निवासं द्वन्द्वस्य यानेन च नाशरूपे गजाननं भक्तियुतं भजामः चतुः पदार्था विविध प्रकाशस् तदेव हस्तं शुचस्तुर्भुजं तं अनाथनाथं च महोदरं वे गजाननं भक्तियुतं भजामः महाकुमारूढमकालकालं विदेहयोगेन च लभ्यमानम् अमायिनं मायिकमोहदं तं गजाननं भक्तियुतं भजामः रविस्वरूपं रविभासहीनं हरिस्वरूपं हरिबोधहीनं शिवस्वरूपं शिवभासनाशं गजाननं भक्तियुतं भजामः महेश्वरीस्थं च सुशक्तिहीनं प्रभुं परेशं परवन्द्यमेवम् अचालकं चालकबीजरूपं गजाननं भक्तियुतं भजामः शिवादिदेवश्च खगैश्च वन्द्यं नरैर्लता वृक्षपशुप्रमुखे चराचरैर्लोकविहीनमेवं गजाननं भक्तियुतं भजामः मनोवचो हीनतया सुसंस्थं निवृत्तिमात्रं ह्यजमव्ययं तं तथापि देवं पुरसंस्थितं तं गजाननं भक्तियुतं भजामः वयं सुधन्या गणपस्तवेन तथैव मर्त्यार्चनतस्तथैव गणेशरूपाश्च कृतास्त्वया तं गजाननं भक्तियुतं भजामः गजाख्यबीजं प्रवदन्ति वेदास् तदेव चिह्नेन च योगिनस्त्वां गच्छन्ति तेनैव गजाननं तं गजाननं भक्तियुतं भजामः पुराणवेदाः शिवविष्णुकाद्या मराशुकाद्या गणपस्तवेव विकुण्ठितः किं च वयं स्तवामो गजाननं भक्तियुतं भजामः मुदगल उवाच एवं स्तुत्वा गणेशानं नेमुः सर्वे पुनः पुनः तानुत्थाप्य वचो रम्यं गजानन उवाचः गजानन उवाच वरं ब्रूत महाभागा देवः सर्षिगणः परं स्तोत्रेण प्रीतिसंयुक्तो दास्यामि वाञ्छितं परं गजानन वचः श्रुत्वा हर्षयुक्ता सुरर्षयः जगुस्तं भक्तिभावेन साश्रुनेत्रा प्रजापते देवर्षय ऊचुः यदि गजानन स्वामिन् प्रसन्नो वरदोऽसि मे तदा भक्तिं दृढां देहि लोभहीनां त्वदीयकां लोभासुरस्य देवेशां कृता शान्तिः सुखप्रदा तया गजदिदं सर्वं वरयुक्तं कृतं त्वया अधुना देवदेवेशां कर्मयुक्ता द्विजातयः भविष्यन्ते धरायां वयं स्वस्थानगास्तथा स्वस्वधर्मरतः सर्वे कृतास्त्वया गजानन अतः परं वरं ढुण्डे याचमानः किमप्यहो यदा ते स्मरणं नाथ करिष्यामो वयं प्रभो तदा संकटहीनान् कुरु त्वं नो गजानन एवमुक्त्वा
भूत्वा प्रणेमुस्तं गजाननमनामयं तानुवाच स प्रीत्यात्मा भक्ताधीनः स्वभावतः। गजानन उवाच यद्यच्च प्रार्थितं देवा मुनयः सर्वमञ्जसा भविष्यति न संदेहो मत्स्यमृत्या सर्वदा हि वः। भवत्कृतमदीयं मे स्तोत्रं सर्वत्र सिद्धिदं भविष्यति विशेषेण मम भक्तिप्रदायकं। पुत्रपौत्रप्रदं पूर्णं धनधान्यप्रवर्धनं सर्वसम्पत्करं देवाः पठनात् श्रवणात् नृणां मारणोच्चाटनादीनि नश्यन्ति स्तोत्रपाठतः। परकृत्यं च विप्रेन्द्राम् अशुभं नैव बाधते संग्रामे जयदं चैव यात्राकाले फलप्रदं। शत्रुच्चाटनादिषु च प्रशस्तं तद्भविष्यति कारागृहतस्यैव बन्धनाशकरं भवेत्। असाध्यं साधयेत् सर्वं मनेनैव सुरर्षयम्। 21 वारं तत् चैकविंशद्दिनावधिं प्रयोगं यः करोत्येवं सर्वसिद्धियुतो भवेत्। धर्मार्थकाममोक्षाणां ब्रह्मभूतस्य दायकं भविष्यति न संदेहः स्तोत्रं मद्भक्तिवर्धनम्। एवमुक्त्वा गणाधीशस्तत्रैवान्तरधीयताम्। मुद्गलपुराणान्तर्गतं गजाननस्तोत्रं श्रीगजाननार्पणमस्तु। ॐ गङ्गणपतये नमः। शान्तिरूपधरं लोभं दृष्ट्वा देवर्षयो मलाः गजाननं निजं नाथं हर्षिता नेमुरादरात्। गजाननं पूजयित्वा विधानेन सुरर्षयः पुनः प्रणम्य तं सर्वे तुष्टुवुः करसम्पुटैः। देवर्षय ऊचुः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामः। मुनीन्द्रवन्द्यं विधिबोधहीनं सुबुद्धिदं बुद्धिधरं प्रशान्तं विकारहीनं सकलामकं वै गजाननं भक्तियुतं भजामः। अमेयरूपं हृदि संस्थितं तं ब्रह्माहमेकं भ्रमणाशकारम् अनादिमध्यान्तमपाररूपं गजाननं भक्तियुतं भजामः। जगत्प्रमाणं जगदीशमेव मगम्यमाद्यं जगदादिहीनं अनात्मनां मोहप्रदं पुराणं गजाननं भक्तियुतं भजामः। न पृथ्वीरूपं न जलप्रकाशनं न तेजसंस्थं न समीरसंस्थं न खेगतं पञ्चविभूतिहीनं गजाननं भक्तियुतं भजामः। न विश्वगं तेजसगं न प्राज्ञं समष्टिव्यष्टिस्थमनन्तगं तं गुणैर्विहीनं परमार्थभूतं गजाननं भक्तियुतं भजामः। गणेशगं नैव च विन्दुसंस्थं न देहिनं बोधमयं न ढुण्डी सुयोगहीनं प्रवदन्ति तत्स्थं गजाननं भक्तियुतं भजामः। अनागतं ग्रैवगतं गणेशं कथं तदाकारमयं वदामः। तथापि सर्वं प्रतिदेहसंस्थं गजाननं भक्तियुतं भजामः।
यदि त्वया नाथ घृतं न किंचित तदा कथं सर्वमिदं भजामि। अतो महात्मा नमचिन्त्यमेव गजानन भक्तियुतं भजामः। सुसिद्धदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम्। अकामिकानां भवबन्धहारं गजाननं भक्तियुतं भजामः। सुरेन्द्रसेव्यं यशुरेः सुसेव्यं समानभावेन विराजयन्तम्। अनन्तबाहो मूषकध्वजं तं गजाननं भक्तियुतं भजामः। सदा सुखानन्दमयं जले च समुद्रजे इक्षुरसे निवासम्। द्वन्द्वस्य यानेन च नाशरूपे गजाननं भक्तियुतं भजामः। चतुः पदार्था विविध प्रकाशस्तदेव हस्तं शुचस्तुर्भुजं तम्। अनाथनाथं च महोदरं वे गजाननं भक्तियुतं भजामः। महाकुमारूढमकालकालं विदेहयोगेन च लभ्यमानम्। अमायिनं मायिकमोहदं तं गजाननं भक्तियुतं भजामः। रविस्वरूपं रविभासहीनं हरिस्वरूपं हरिबोधहीनं शिवस्वरूपं शिवभासनाशं गजाननं भक्तियुतं भजामः। महेश्वरीस्थं च सुशक्तिहीनं प्रभुं परेशं परवन्द्यमेव। अचालकं चालकबीजरूपं गजाननं भक्तियुतं भजामः। शिवादिदेवश्च खगैश्च वन्द्यं नरैर्लता वृक्ष पशु प्रमुखे चराचरैर्लोकविहीनमेव गजाननं भक्तियुतं भजामः। मनोवचोहीनतया सुसंस्थं निवृत्तिमात्रं यजमव्ययं तं तथापि देवं पुरसंस्थितं तं गजाननं भक्तियुतं भजामः। वयं सुधन्या गणपस्तवेन तथैव मर्त्यार्चनतस्तथैव गणेशरूपाश्च कृतास्त्वया तं गजाननं भक्तियुतं भजामः। गजाख्यबीजं प्रवदन्ति वेदास्तदेव चिह्नेन च योगिनस्त्वां गच्छन्ति तेनैव गजाननं तं गजाननं भक्तियुतं भजामः। पुराणवेदाः शिवविष्णुकाद्या मराशुकाद्या गणपस्तवेवै विकुण्ठितः किं च वयं स्तवामो गजाननं भक्तियुतं भजामः। मुदगल उवाच एवं स्तुत्वा गणेशानं नेमुः सर्वे पुनः पुनः तानुत्थाप्यवचो रम्यं गजानन उवाच। गजानन उवाच वरं ब्रूत महाभागा देवः सर्षिगणः परं स्तोत्रेण प्रीतिसंयुक्तो दास्यामि वाञ्छितं परं। गजानन वचः श्रुत्वा हर्षयुक्ता सुरर्षयः जगुस्तं भक्तिभावेन साश्रुनेत्रा प्रजापते। देवर्षय ऊचुः यदि गजानन स्वामिन् प्रसन्नो वरदोऽसि मे तदा भक्तिं दृढां देहि लोभहीनां त्वदीयकां। लोभासुरस्य देवेशं कृता शान्तिः सुखप्रदा तया गजदिदं सर्वं वरयुक्तं कृतं त्वया। अधुना देवदेवेश कर्मयुक्ता द्विजातयः
भविष्यन्ति धरायां वयं स्वस्थानगास्तथा स्वस्वधर्मरतः सर्वे कृतास्त्वया गजानन अतः परं वरं ढुण्डे याचमानः किमप्यहो यदा ते स्मरणं नाथ करिष्यामो वयं प्रभो तदा संकटहीनान्वै कुरु त्वं नो गजानन एवमुक्त्वा प्रणेमुस्तं गजाननमनामयं तानुवाच स प्रीत्यात्मा भक्ताधीनः स्वभावतः गजानन उवाच यद्यच्च प्रार्थितं देवा मुनयः सर्वमञ्जसा भविष्यति न सन्देहो मत्स्यमृत्या सर्वदा हि वः भवत्कृतमदीयं मे स्तोत्रं सर्वत्र सिद्धिदं भविष्यति विशेषेण मम भक्तिप्रदायकं पुत्रपौत्रप्रदं पूर्णं धनधान्यप्रवर्धनं सर्वसम्पत्करं देवाः पठनात् नृणां मारणोच्चाटनादीनि नश्यन्ति स्तोत्रपाठतः परकृत्यं च विप्रेन्द्राम् अशुभं नैव बाधते संग्रामे जयदं चैव यात्राकाले फलप्रदं शत्रोच्चाटनादिषु च प्रशस्तं तद्भविष्यति कारागृहतस्यैव बन्धनाशकरं भवेत् असाध्यं साधयेत् सर्वं मनेनैव सुरर्षयम् एकविंशतिवारं तत् चैकविंशद्दिनावधिं प्रयोगं यः करोत्येवं सर्वसिद्धियुतो भवेत् धर्मार्थकाममोक्षाणां ब्रह्मभूतस्य दायकं भविष्यति न सन्देहः स्तोत्रं मद्भक्तिवर्धनम् एवमुक्त्वा गणाधीशस्तत्रैवान्तरधीयताम् मुद्गलपुराणान्तर्गतं गजाननस्तोत्रं श्रीगजाननार्पणमस्तु। ॐ गं गणपतये नमः।